शिरो मे राघवः पातु बालं दशरथात्मजः कौसल्येयो दृश पातु विश्वामित्रप्रियश्रुतिः घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधि पातु कण्ठं भरतवन्दितः स्कन्दो दिव्यायुधः पातु भुजो करो सीता पतिपातु हृदयं जामदग्निजित मध्यं पातु खरध्वंसी नाभिं जाम्बदश्रयः सुग्रीवेषकटिपातु शक्तिनीहनुमत्प्रभुः ऊरु रघुत्तमः पातु, पातु। रक्षः कुलविनाशकृत जानुनी सेतुकृत्पातु जङ्घे दशमुखान्तकः पादो विभीषणश्रिदः रामो पातु रामोऽखिलम्ब शिरो मे राघवः पातु बालं दशरथात्मजः कौसल्येयो दृश पातु विश्वामित्रप्रियश्रुतिः घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः जिह्वाम् विद्यानिधि पातु कण्ठं भरतवन्दितः स्कन्दो दिव्यायुधप्पातु भुजो भग्नेशकार्मुकः करोसीतापतिः पातु हृदयं जामदग्निजित मध्यं पातु खरध्वंसी नाभिं जाम्वदश्रयः सुग्रीवेशकटिपातु शक्तिनी हनुमत्प्रभुः ऊरु रघुत्तमः पातु रक्षः कुलविनाशकृत जानुनी सेतुकृत्पातु जङ्घे दशमुखान्तकः पादो विभीषणश्रितः पातु रामोऽखिलम्ब शिरो मे राघव पातु बालं दशरथात्मजः कौसल्येयो दृशो पातु विश्वामित्रप्रियश्रुतिः घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधि पातु कण्ठम् भरतवन्दितः स्कन्दो दिव्यायुधः पातु भुजो भग्नेशकार्मुकः करो सीतापतिपातु हृदयं जामदग्निजित मध्यं पातु खरध्वंसी नाभिं जाम्बद अश्रयः सुग्रीवेशकटिपातु शक्तिनी हनुमत्प्रभुः ऊरु रघुत्तमप्तु रक्ष कुलविनाशकृत जानुनी सेतुकृत्पातु जङ्घे दशमुखान्तकः पादो विभीषणश्रिदः पातु रामोऽखिलम्ब शिरो मे राघवः पातु बालं दशरथात्मजः कौसल्येयो दृशो पातु विश्वामित्रप्रियश्रुतिः घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधि पातु कण्ठं भरतवन्दितः स्कन्दो दिव्यायुधः पातु भुजो भग्नेशकार्मुकः करोसीतापतिपातु हृदयं जामदग्निजित मध्यं पातु खरध्वंसी नाभिं जाम्बदश्रयः सुग्रीवेशकटिपातु शक्तिनीहनुमत्प्रभुः ऊरु रघुत्तमः पातु, पातु। रक्षः कुलविनाशकृत जानुनी सेतुकृत्पातु जङ्घे दशमुखान्तकः पादो विभीषणश्रिदः रामो पातु रामोऽखिलम्ब शिरो मे राघवः पातु बालं दशरथात्मजः कौसल्येयो दृश पातु विश्वामित्रप्रियश्रुतिः घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधि पातु कण्ठं भरतवन्दितः स्कन्दो दिव्यायुधप्पातु भुजो भग्नेशकार्मुकः करोसीतापतिः पातु हृदयं जामदग्निजित मध्यं पातु खरध्वंसी नाभिं जाम्वदश्रयः सुग्रीवेशकटिपातु शक्तिनी हनुमत्प्रभुः ऊरु रघुत्तमः पातु कुलविनाशकृत जानुनी सेतुकृत्पातु जङ्घे दशमुखान्तकः पादो विभीषणश्रितः रामो पातु रामोऽखिलम्ब शिरो मे राघव पातु दशरथात्मजः कौसल्येयो दृशो पातु विश्वामित्रप्रियश्रुतिः घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधि पातु कण्ठं भरतवन्दितः स्कन्दो दिव्यायुधः पातु भुजो भग्नेशकार्मुकः करो सीतापतिपातु हृदयं जामदग्निजित मध्यं पातु खरध्वंसी नाभिं जाम्बद अश्रयः सुग्रीवेशकटि पातु शक्तिनि हनुमत्प्रभुः ऊरु रक्ष रक्षः कुलविनाशकृत जानुनी सेतुकृत्पातु जङ्घे दशमुखान्तकः पादो विभीषणश्रिदः पातु रामोऽखिलम्ब शिरो मे राघवः पातु बालं दशरथात्मजः कौसल्येयो दृशो पातु विश्वामित्रप्रियश्रुतिः घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधि पातु कण्ठं भरतवन्दितः स्कन्दो दिव्यायुधः पातु भुजो भग्नेशकार्मुकः करोसीतापतिः पातु हृदयं जामदग्निजित मध्यं पातु खरध्वंसी नाभिं जाम्बदश्रयः सुग्रीवेशकटिपातु शक्तिनीहनुमत्प्रभुः ऊरु रघुत्तमः पातु, पातु। रक्षः कुलविनाशकृत जानुनी सेतुकृत्पातु जङ्घे दशमुखान्तकः पादो विभीषणश्रिदः पातु रामोऽखिलम्ब शिरो मे राघवः पातु बालं दशरथात्मजः कौसल्येयो दृश पातु विश्वामित्रप्रियश्रुतिः घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधि पातु कण्ठं भरतवन्दितः स्कन्दो दिव्यायुधप्पातु भुजो भग्नेशकार्मुकः करो सीतापतिः पातु हृदयं जामदग्निजित मध्यं पातु खरध्वंसी नाभिं जाम्वदश्रयः सुग्रीवेशकटिपातु शक्तिनि हनुमत्प्रभुः ऊरु रघुत्तमः पातु रक्षः कुलविनाशकृत जानुनी सेतुकृत्पातु जङ्घे दशमुखान्तकः पादो विभीषणश्रितः पातु शिरोमे शिरो मे राघव पातु दशरथात्मजः कौसल्येयो दृशो पातु विश्वामित्रप्रियश्रुतिः घ्राणम् पातु मखत्राता सौमित्रिवत्सलः जिह्वां विद्यानिधि पातु कण्ठम् भरतवन्दितः स्कन्दो दिव्यायुधः पातु भुजो भग्नेशकार्मुकः करो सीतापतिपातु हृदयं जामदग्निजित मध्यं पातु खरध्वंसी नाभिं जाम्बद अश्रयः सुग्रीवेशकटिपातु शक्तिनि हनुमत्प्रभुः ऊरु रघुत्तमपातु रक्ष कुलविनाशकृत जानुनी सेतुकृत्पातु जङ्घे दशमुखान्तकः पादो विभीषणश्रितः पातु रामोऽखिलम्ब शिरो मे राघवः पातु बालं दशरथात्मजः कौसल्येयो दृश पातु विश्वामित्रप्रियश्रुतिः घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधि पातु कण्ठं भरतवन्दितः स्कन्दो दिव्यायुधः पातु भुजो भग्नेशकार्मुकः करोसीतापतिपातु हृदयं जामदग्निजित मध्यं पातु खरध्वंसी नाभिं जाम्बदश्रयः सुग्रीवेशकटिपातु शक्तिनीहनुमत्प्रभुः ऊरु रघुत्तमः पातु, पातु। रक्षः कुलविनाशकृत जानुनी सेतुकृत्पातु जङ्घे दशमुखान्तकः पादो विभीषणश्रिदः रामो पातु रामोऽखिलम्ब शिरो मे राघवः पातु बालं दशरथात्मजः कौसल्येयो दृशो पातु विश्वामित्रप्रियश्रुतिः घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधि पातु कण्ठं भरतवन्दितः स्कन्दो दिव्यायुधः पातु भुजो भग्नेशकार्मुकः करो सीतापतिः पातु हृदयं जामदग्निजित मध्यं पातु खरध्वंसी नाभिं जाम्वदश्रयः सुग्रीवेशकटिपातु शक्तिनि हनुमत्प्रभुः ऊरु रघुत्तमः पातु रक्षः कुलविनाशकृत जानुनी सेतुकृत्पातु जङ्घे दशमुखान्तकः पादो विभीषणश्रितः पातु रामोऽखिलं वपुः